आचार्या स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलाण्डकोटि ब्रह्माण्ड नायकस्य श्रीभू नीला समेत श्री श्रीनिवासस्वामिनः वैवाहिक कल्याण महोत्सवम् అస్య యజమానస్య. అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి, మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. శ్రీవేంకటేశమతి సుందర మోహనాంగం శ్రీభూమికాంతమరవిందదలాయతాక్షం ప్రాణప్రియా పరమపంకజ కంభుకంఠం బ్రహ్మేశవంద్యవరదం అమృతం భజామి. భృగ్వత్రికస్య మమరీచ మధ్యే స్థిత్వాసనే కుసుమయే సముదీరయంతం శ్రీశాస్త్రసారమఖిలం విఖనో మునీంద్రం భూయో నమామి భువనైకగురుం ప్రసన్నం. శ్రీమతే వికనసే నమః. భృగుమరే చిత్రికశ్యపేభ్యో నమః. శుక్లాంబరధరం విష్ణుం శ్రీవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్యత్విరతవక్త్రాత్యాః పారిషత్యాః పరశరం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే. ప్రాణానాయమ్యా. ఓం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీయపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండరాజకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీనివాస స్వామినః వైవాహికోత్సవ కర్మాంగం స్థండిల పరిధిపరిస్తరణ సర్వోపకరణ శుద్ధ్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యాహ వాచనాఖ్యం. कर्म करिष्यन्नादो निर्विघ्नेन प्रसमा आवाप्यर्थं विश्वक्सेन आराधनाख्यं च कर्मणि तरङ्गकरकाराधनं करिष्ये। ओं धारासुरप्तशिरमानशेषु परिपूरितेषु अपोऽभिगृह्णन् प्रतिमादकिष्ये कृणोमि दत्तागुं चितरगुं च धर्मा इदमापश्यमाश्यपदमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमाः पुण्याः पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये ते शतं वरुणे सहस्रं यज्ञया पाशापितरा पुत्रा तेभ्यो न इन्द्रस्य वितोदविष्णर्विश्वे देवामञ्जन्मृतस्वस्या अस्मिन् कुम्भे मुं वरुणमावाहयामि प्रचेतसमावाहयामि रक्तां प्रधनमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः इदमासनं वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन प्रथमा आवाप्यर्थं विश्वक्सेन आराधनं करिष्ये। विश्वक्सेनं चतुर्बाहुं शङ्करचक्रसमन्वितं जगापतिं शृङ्गकेतुं सपुष्परथवाहनं पूर्वाचारोद्धवं देवं दक्षिणा मुखमर्चयेद आग्नेयो यस्मात् त्वा विश्वे सदा त्वं महितो न शम्भो वैराजन्दे धननिधत्तां प्रेष्यामदेशो विबधानामनादर्यामे सस्तान्तरितां तथा पद्मागारमण्डले ओं भूः विश्वक्सेनमावाहयामि ओं भवः शान्तमावाहयामि ओं स्वाहा हरमावाहयामि ओं भूर्भुवः अमितमावाहयामि नित्यानुवाजनमावाहयामि तद्दक्षिणे सूत्रपदीमावाहयामि वामे जिगामावाहयामि सूत्रपदे दिगा समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः पुष्पाणि समर्पयामि विश्वक्सेनाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। ओं विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् राण्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रशमात्यज कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिरणज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये। वात्स्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु। प्रजापति प्रियतां प्रियतां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि। ओं मतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वासुरे त्रीणि पदां विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो वरदानि विस्पशे इन्द्रस्य यद्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि क्षुराततं तद्विप्रासो विपन्यपोजा कृपागुं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदाः सनरस्य प्रियं सते द्रविणोदा वीरपदे मिषन्नो द्रविणोधारा आसते दीर्घवायुः यत्पुण्यं नक्षत्रं तद्भक्कुर्वीतो भव्युषं यदा वै सूर्यमुदेति अथ नक्षत्रं नयति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् गर्वेद यत्कार्ये स्यात् पुण्याह एव कृते। ओं भूः भूर्भुवस्वरां श्री भगवदाग्नया भवत्कैङ्कररूपं श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माकं पुण्याहं भवन्तो भ्रमन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पूर्वोक्तकर्मणि पूर्वोक्तयजमानाय पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणे स्वस्ति रुध्यास्म हव्येन नमधोपसत्यामित्रं देवं मित्रधेयन्नो अस्तु अनुराधाने हविषा वर्धयन्तः शतं जीवेम शरदस्य वीराः। ओं भूः भूर्भुवस्वरां पुण्याहं ऋद्धिं भवन्तो भ्रमन्त कर्म ऋद्ध्यतां पुण्याहं ऋद्धिं भवन्तो भ्रमन्त कर्म ऋद्ध्यतां पुण्याहं ऋद्धिं भवन्तो भ्रमन्त कर्म ऋद्ध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानमूर्ते तथातन महेरणाय चक्षसे यो वश्वतमोरसस्तस्य भार्यते हनः उशतीर्ममातरः तस्मा अरङ्गमाममोयस्य क्षया जजन्पथा आपो जनयथा जनः। ओं पवमानः सुवर्जनः पवित्रेण विजर्षणिः यः पोथा स पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयमः जातवेदः पवित्रवदे पवित्रेण पुनाहिमा शुक्रेण देवनीत्यते अग्ने कृत्वा कृतो कुम्रणो यत्ते पवित्रमर्चषि अग्ने मिततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागादे यस्यै बक्वे स्तनपो वेदपृष्ठाः तया मदन्तः राज्ञेषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पिचसापयोभिः अर्तावरे यज्ञये मा पुनीतां बृहद्भिः सवितस्तृभिः वरिशिष्टैर्ते ममन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगुं रसं सर्वगं सपूतमस्यादि स्थितिं मातरिष्वणा पावमानीर्यो अध्येति ऋषिभिः संभृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधोदकं पावमानी स्वस्त्यगणीः सुदुःखाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितं पावमानीर्तिशन्तु नः यमल्लोकमथो अमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पापमानी स्वस्त्यगणीः सुदुःखाहि घृतश्चितः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्य नीते सहमापणात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु तच्चयोरावृणीमहे गादं यज्ञाय गादं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः मूर्धन्यगातुभेषजं षण्णो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्रात्यान्तिषि देवार्चयो मार्जयन्तां दक्षिणायान्तिषि मासाः पितरो मार्जयन्तां प्रतीत्यान्तिषि गृहाः पशवो मार्जयन्तामतीत्यान्तिस्याप मोषधयो वनस्पतयो मार्जयन्तामूर्ध्वायान्तिषि दिग्नः संवत्सरो यज्ञपितर्मार्जयन्तामतो धराधरेर्नायेभ्यो मार्जयन्ताम् अणोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य जन्तोः समकृतं पश्यति वेदशोको धातुप्रधानान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चितः समिधः सप्त जिह्वाः सप्त इमे लोका ये चुचरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्त अतः समुद्रायरयस्य सर्वे स्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतस्य विश्वामोषधयो रथास्य येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवीना प्रशर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागस्पृथिदर्वणानागुं सोमः पवित्रमत्येतिरे भन्ने अजामेकां लोहितशुक्लकृष्णां भक्मीं प्रजां जनयन्तीं स्वरूपाम् अजोक्येकोचमानो नुषे तेजः आत्येनां भुक्तभोगा मजान्यः। वरुणाय नमः विश्वक्सेनाय नमः पुनःपादृघ्याचमनीं समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिकोत्सवकर्माङ्गं प्रतिशरबन्धन देवताराधनं करिष्ये। ओम यमर्पयन्ति मणयो हविर्योजो हिडानिर्विबुधा विराजन्ने तम्मय दोषाय स्याननाग्नं विपिनानि पतन्तु। ओम श्री समावाहयामि सहस्रजीरुषमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्र अधिष्ठान देवताभ्यो नमः। शेषाय नमः। शरणं समर्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुष्पाणि समर्पयामि, गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, सर्वोपचारान् समर्पयामि। ओम स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदेतरनर्वणाः स्वस्ति पूषा असुरो दधातन स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायमपप्रवामहे सोमं स्वस्ति भवानस्य यस्पतेः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः। विश्वे देवानो अत्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा आवन्त्रभवः स्वस्तये स्वस्ति नो रुद्रः पात्वं भासः स्वस्ति मित्रा वरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रस्याग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति बन्धामनूजरेम सूर्याचन्द्रमधा विवा पुनर्दधराज्ञादाजानता सङ्गामे स्वस्त्ययानन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहद्यशोनावामिवारोहेम अम्भोमुचामाङ्गिरसङ्गयं च स्वस्त्यात्रेयं मनासा चतार्क्ष्यं प्रजातपानिशरणं प्रपद्ये स्वस्तिशं बाधे स्वभायन्नो अस्तु शुभागुं शुभाम्। శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినః వైవాహిక కర్మాంగమోపాసాగ్నౌ అగ్ని ప్రతిష్ఠాపనం కరిష్యే. తోన్వింద్రం స్తవామ శుద్ధం శుద్ధేన సామ్నా శుద్ధైరుక్తైర్వా వృద్ధాంశం శుద్ధ ఆసీర్వాన్ మమక్తే ఇంద్ర శుద్ధో న ఆగహి శుద్ధ శుద్ధాభిరోధమిః శుద్ధో రయం నిధారయ శుద్ధో మమత్తి సౌమ్యః ఇంద్ర శుద్ధో హినో రయం శుద్ధో రత్నాని దాశునే శుద్ధో వృత్నాని జగ్నసే శుద్ధో వాజం శిరాసతి మక్యం యంతమభయాని హవ్యాకృతి సత్యా మనసో మే అస్తు ये నోమానికాంగతమచ్చరాహం విశ్వే దేవాసో అధిభూజతా మే దేవీ శృణుర్వేర్ణకృణోత విశ్వే దేవాస ఇహ వీరయత్థం మాహాస్మిః ప్రజయామాతనోభిర్మారధామత్వశతే సోమరాజన్ జాతవేదో భువనస్య నేతయః తపసో యత్య నిశ్యతే అగ్నిమశ్వత్థాదిరిహ వ్యవాహకం సమీగర్భాంజనయన్యోమయో భూః ఘృతప్రదీకో ఘృతయో నిరగ్నికృతైः సమిద్ధో ఘృతమస్యాన్నం ఘృతప్రశస్త్వాద్రేదో వహంతి ఘృతం పిబన్ సుఖితాయక్షిదేవాన్ అతిథేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసుమా బ్రహ్మజ్ఞానం ప్రథమం పురస్తాత్ శ్రీమతస్సురుచో వేన ఆవహ సబుద్ధ్రియా ఉపమా అస్య విష్టాసతస్య యోని మధురస్య మహాభూం భూపహానమావాహయామి ఓం భో ప్రజాపతిమావాహయామి ఓం సమపితామహమావాహయామి ఓం భూర్భువస్వర హిరణ్యగర్భమావాహయామి బ్రహ్మణే నమః ఇదమాసనం సోమోధేనుకం సోమో అర్వంతవాచకం సోమో వీరంకరమన్యంద్రాదు సారణ్యం విదత్యకం దుర్హేకం దుస్రవణం యోధరాజ తస్మై ఓం భూస్వమావాహయామి ఓం భవర్యజ్ఞాంకమావాహయామి ఓం సవరిందమావాహయామి ఓం భూర్భువస్వశ్చంద్రమావాహయామి సోమస్య గీనామాసనం బ్రహ్మణే నమః సర్వోపచారాన్ సమర్పయామి సోమాయ నమః సర్వోపచారాన్ సమర్పయామి బ్రహ్మన్ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావర్ధయత్తన్నాగస్య సుహృతాం యత్ర ఓం ప్రోక్ష్య సోమ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావర్ధయత్తన్నాగస్య పృష్ఠేనమానోऽస్తు సప్తర్షీనాగం సుహృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధేః ఓం ప్రోక్ష్య పవిత్రే स्तो వైష్ణవ్యే स्तो యజ్ఞయే स्तो వాయుభూతే स्तो విష్ణోర్మనసాభూతే स्तो యజ్ఞస్య పావనే స్తః పురుషस्य పవిత్రే स्तो వైష్ణవ్యో దేవశబ్దప్రసోపనాత్తచ్చిత్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిరామో దేవీర్గ్రేపమో అగ్నే గుమోగ్రయమం యజ్ఞం నయదాగ్నే యజ్ఞమదం ధత్త యుష్మానింద్రో వృణీత ప్రతూర్యే యూయమింద్రమవృణీర్ధం ప్రతూర్యే ప్రోక్షితాస్థావిష్ణుమావాహయామి మహావిష్ణుమావాహయామి సదావిష్ణుమావాహయామి వ్యాపినారాయణమావాహయామి బ్రహ్మణవ ప్రణేష్యామి యజమానవాజం యజ్ఞాప్రణే యజ్ఞం దేవతావర్ధయత్తన్నాగస్య పృష్ఠే యజమానోస్తప్తర్హీనాగం సుహృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధేః ఓం ప్రణయా సోమాపు ప్రణేష్యామి యజమానవాజం యజ్ఞాప్రణే యజ్ఞం దేవతావర్ధయత్తన్నాగస్య పృష్ఠే యజమానోస్తప్తర్హీనాగం సుహృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధేః ఓం ప్రణయా కోమ ప్రణీత సమ ప్రణయత్వాపో దేవీ ప్రణయాని యజ్ఞకం సకం సాధయంతునః ఇదం వదంతి కృతపట్టాపదాగస్త్రపోషం యజమాన్యంఛతీః కోవో యునక్త్ సమో యునక్త్ సంవిశంతాన్ దేవీర్విష పాత్రాని దేవ యత్యాయై ప్రజాపతిమావాహయామి ఇంద్రమావాహయామి అగ్నిమావాహయామి సోమమావాహయామి అగ్నిమావాహయామి సోమమావాహయామి అగ్నిశోమావాహయామి ప్రజాపతిమావాహయామి బ్రహ్మాణమావాహయామి ఇంద్రమావాహయామి వసూనావాహయామి వృతావాహయామి రుద్రానావాహయామి అపవోపస్పృశ్య శ్రీమహావిష్ణుమావాహయామి బృహస్పతిమావాహయామి మిత్రమావాహయామి వరుణమావాహయామి ఆదిత్యానావాహయామి స్తునావాహయామి పూషణమావాహయామి కక్షమావాహయామి కక్షదేవత సోమమావాహయామి వైవాహిక యజ్ఞమావాహయామి యజ్ఞ విశ్వాన్ దేవానావాహయామి సర్వదేవానావాహయామి ఆజ్యభాగే ప్రజాపతయే శృణోమామి బ్రహ్మణే శృణోమామి ఇంద్రాయ శృణోమామి అగ్నయే శృణోమామి సోమాయ శృణోమామి అగ్నయే శృణోమామి సోమాయ శృణోమామి అగ్నిశోమాభ్యాం శృణోమామి ప్రజాపతయే శృణోమామి బ్రహ్మణే శృణోమామి ఇంద్రాయ శృణోమామి వసుభ్యో శృణోమామి మృద్భ్యో శృణోమామి రుద్రేభ్యో జుష్టం నిర్వమామి అపవుపస్పృశ్య శ్రీమహావిష్ణవే శృణోమామి బృహత్పయే శృణోమామి మిత్రాయ శృణోమామి మృడాయ శృణోమామి ఆదిత్యేభ్యో జుష్టం నిర్వమామి అస్మిభ్యాన్ శృణోమామి పూష్ణే శృణోమామి కక్షాయ శృణోమామి కక్షదేవత సోమాయ శృణోమామి వైవాహిక యజ్ఞాయ శృణోమామి యజ్ఞదేవత విశ్వేభ్యో దేవేభ్యో जुष्टं निर्वमामि सर्वदेवेभ्यो जुष्टं निर्वमामि आद्यं तृप्तिस्त्रयामि जलं तृप्तिस्त्रयामि अग्नेत्योदनसि समिदसि स्वाहा अमृतमसमारुणमसि अन्तरितकमृक्षोऽन्तरिता अरातयः प्रत्युष्टकमृक्ष प्रत्युष्टा आराधयः चित्पतिस्तापना तच्छिद्रेण पवित्रेण मधो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्तापना तच्छिद्रेण पवित्रेण मधो सूर्यस्य रश्मिभिः स्वाहा देवस्तापना तच्छिद्रेण पवित्रेण मधो सूर्यस्य रश्मिभिः स्वाहा आग्रसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षद आद्यदुर्भरिमामे अग्निष्टकाधे नमः सन्त्वेकाच शतं च सहस्रं च युतं च नियतं च प्रयतं च अर्पदं च न्यर्पदं च समत्रश्च मध्यं चान्तस्य परार्थस्य मामे अग्निष्टकाधे नमः सन्तु इन्द्राय नमः अग्नये नमः यमाय नमः नृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सुहोदसे नमः जनाप्रमे नमः विसर्पणे नमः। वैश्वानराय नमः जातवेदसे नमः दितेन मन्यस्वानपदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसुमा षष्ठी शतसहस्रान्निजनमक्रयमर्पदमानया अयन्त यद्म आत्मा जातवेदस्तेनेत्यस्ववर्तस्वजेतवर्तयदास्मान् पृथिका पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा। नैऋत्यादीशानान्तं इन्द्राय स्वाहा। अग्नये स्वाहा। सोमाय स्वाहा। अग्निसोमाभ्यागु स्वाहा। प्रजापतये स्वाहा। ब्रह्मणे स्वाहा। इन्द्राय स्वाहा। वसुभ्य स्वाहा। मरुद्भ्य स्वाहा। रुद्रेभ्य स्वाहा। अपमुपस्पृश्य श्रीमहाविष्णवे स्वाहा। बृहस्पतये स्वाहा। मित्राय स्वाहा। वरुणाय स्वाहा। आदित्येभ्य स्वाहा। स्तुभ्यागु स्वाहा। पूष्णे स्वाहा। कक्षाय स्वाहा। कक्षदेवतहोमाय स्वाहा। वैवाहिकयज्ञाय स्वाहा। यज्ञदेवत विश्वेभ्यो देवेभ्य स्वाहा। सर्वदेवेभ्य स्वाहा। द्रव्याभिकार्यामुं भू स्वाहा। आमुं भव स्वाहा। आमुं सव स्वाहा। आमुं भूर्भव स्व स्वाहा। हरितेन्वमग्स्ताः अनवरेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसवितप्राधामीः। ओं भूः भूर्भुवः सदेव देवस्य भगवतो नारायणस्य श्रीपरे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवक्रमाङ्कम् आघारान्ते स्वरमन्त्राक्षरक्रियादोषप्रायश्चित्तार्थम् अतो देवादि वैष्णवहोमं होष्येतेन पुण्यस्वानपदेन पुण्यस्वान् सरस्वतेन पुण्यस्वान् देवसवितप्रसुमा। ॐ अतो देवा अवन्दनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा नदधेपनं समूढमस्य भागं श्रे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यति यतो प्रदानि पुष्पसि इन्द्रस्य कृत्यस्य घा स्वाहा। तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिमेव चक्षुणादृग् स्वाहा। तद्विप्रासोऽपि मन्यमो जागृवागं सस्समिन्धरे विष्णोर्यत्परमं पदक स्वाहा। ॐ भू स्वाहा। ॐ भव स्वाहा। ॐ सव स्वाहा। ॐ भूर्भुवः स्व स्वाहा। अदितेन्वमग्स्ताः अनमदेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसमितप्रासामीः। ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము వీడేమోలిందరో విభవము నేడు వీడేమోలిందరో విభవము నేడు ఆడరు పాడరు అప్సరోగణము వీడేమోలిందరో విభవము నేడు ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము. కమలారమణుని కళ్యాణమునకు తమినదే గరుడ ధ్వజమెసగి కమలారమణుని కళ్యాణమునకు తమినదే గరుడ ధ్వజమెసగే తెమలుచు మ్రోసెను దివ్య దుందుగులు గమనించరు దివి గణ దేవతలు తెమలుచు మ్రోసెను దివ్య దుందుగులు గమనించరు దివి గణ దేవతలు ఆడరు పాడరు అప్సరోగణము వీడేమోలిందరో విభవము నేడు ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు. జయగలక్ష్మీ విభుని పెండ్లికిని బలసి అంకురార్పణమదివో. వెలయగలక్ష్మీ విభుని పెండ్లికిని బలసి అంకురార్పణమదివో. కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు. కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు. ఆడరు పాడరు అప్సరోగణము వీడేమోలిందరో విభవము నేడు. ఆడరో పాడరో అప్సరోగణము. ఆడరో పాడరో అప్సరోగణము. ప్రియమానస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానాం అనేక కోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజో వాయువ్యాకాశ అహంకార మహదవ్యక్తాఖ్య సప్తావరణీరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీ వరాహ కూర్మానంతాష్టదిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సవర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అధోభాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత వామన కుముదాంజన పుష్పనంద సార్వభౌమ సుప్రతీకాఖ్య అష్టదిక్తండి శుండాదండోత్తంభిరే అమరాపదే తేజోపదే సంయమనే రక్షోపదే సింధుపదే గంధవత్యలకాపదే యశోపదే త్యష్టదేవ పురీ విరాజతే ఇంద్రాగ్నియమనిర్వరణ వాయుకుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకా లోకా జలవలయితే లవణేక్షుసురా సర్పితక్షేర సుత్తోదకాఖ్య సప్తార్ణవ పరివృతే జంభోప్లక్ష కుచక్రం చ శాకశాల్మలి పుష్పరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రమలయ సఖ్య అదృక్షద్వింధ్య పారియాత్రాఖ్య సప్తకులపర్వత విరాజితే భారతయం పురుష హారీలావృత భద్రాశ్వకేతుకమాలక హిరణ్యకరమణక గురువరషాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకసేరుతామ్రకభస్తి పున్నాక గంధర్వ సౌమ్య వర్ణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మమ అనేక జన్మసు ఇహ జన్మ నిచాయేతత్ క్షణపర్యంతం బాల్య యౌవన కౌమార వార్ధికేషు దహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశ పూర్వేషాం దశాపరేషాం మత్వంశ్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం కుంభీపాకలోహిత ధామాతప సంఘాతకాల సూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తనే సూర్యమండలపర్యంతం కృతనాశేర్వర్షసహస్రావధానే ఏకైకతనాపకర్షణక్రమేణ సర్వరాస్యవకర్షణ సంహితకాలే శ్రీహరిలోకే నివాసచిత్యర్థం త్రిగణీకృతాగ్నిష్టోమ అతిరాత్రాప్తోర్యామశాంతపనవాజపేయ పౌండరీకాశ్వమేధాధి శతకృతు పుణ్యఫలామాప్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సామీప్య సారూప్య సాయుజ్య పదమితి చతుర్విధ మోక్షఫలసిత్యర్థం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః శ్రీ విఖనో మునీంద్రమదానసారవిర్భృగ్వాదిభిర్మన్వాదిభిర్వశిష్టాదిభిः దివ్య మహర్షిభిः రిక్త గుహ్య ధర్మ పురాణ ఇతిహాస కల్పోక్త సకల ఫలామాప్యర్థం కన్యాదానం కరిష్యే. ఓం అస్య శ్రీమదాదినారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర శార్ంగ కౌమోదకీ నందకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమత్ వైఖానస భగవత శాస్త్ర ప్రకారేణ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగేన సమారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణ భూషస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కర్మణో ఖ్యాతివశాత్ ఉత్పత్తి స్థితిలయ కారణ భూషస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుటమకుటమణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ అంగీరసవారః సత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోభిశోభితాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినౌ శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాధర్మణ సకల వేదాధ్యాయనీం భార్గవస్యమన ఆప్నమాన్ ఔర్వవేదల పంజారుషేయ ప్రబలాన్విత భార్గవసగోత్రోద్భవీం సర్వాలంకారపదీం సర్వాంగనా సమ్మోహన సంసీమిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అయోనిజాం భృగోः సంకల్పతనయాం ఉత్తర ఫల్గుణీ నక్షత్రే కన్యారాసౌ జాతాయాం శ్రీ శ్రీదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. ఋగ్యజుస్సామాధర్మణ సకల వేదాధ్యాయనీం కాశ్యప ఆవత్సారణీ ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యప సగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహో శ్యామలాంగీం కశ్యప ప్రజాపతేః సంకల్పతనయాం రేవతీ నక్షత్రే మీనరాసౌ జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకజగేర్య కన్యా సాలంకృతాం సాధ్వీం సుశీలాయ సుమేధసేద్ ప్రయతోహం ప్రగచ్ఛామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రియాతు కమలాపతిః కన్యాదాన ముహూర్త సుముహూర్తో అస్తు. Thank you. प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री ध्रुवन्ते राजा वरुणो ध्रुवन्ते मो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रं धारयतां ध्रुवाम्। श्रीदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्तो अस्तु। सुप्रतिष्ठितमस्तु। प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री। भूदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्तो अस्तु। सुप्रतिष्ठितमस्तु। కంటిమయ్యని చేతలు కన్నుల పండుగగాను పెంటలైన ముచ్చటలే ప్రియము నీకు. కంటిమయ్యని చేతలు కన్నుల పండుగగాను పెంటలైన ముచ్చటలే ప్రియము నీకు. కంటిమయ్యని చేతలు కన్నుల పండుగగాను. ఇంపులు నీకు. మంతన మాడేటి వేళ మజ్జన మాడేటి వేళ ఇంటి తోడి సరసములు ఇంపులు నీకు. అంతలో కప్పురకాపు అవధరించేటి వేళ సంతతపు వసంతము చవులు నీకు. అంతలో కప్పురకాపు అవధరించేటి వేళ సంతతపు వసంతము చవులు నీకు. కంటిమయ్యని ఓం అగ్నిరేత ప్రథమో దేవతానాగం సోऽस्य ప్రజాముంచనమృత్యపాశాత్ తతైకం రాజావరణోన్నమంజనాం యధేయకు స్త్రీ పౌత్రమగన్నరోధాత్ స్వాహా. ఇమం మే వరుణశ్రుతిహపమద్యాచమృడయా రామవశ్వరాజగే స్వాహా. తత్వాయామి బ్రహ్మణా మందమాన సదాశాస్తి గితమానో హవిర్భిः అహేడమానో వరుణేహ బోదృశకం ఆయు ప్రమోషే స్వాహా. తన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేడో వయాసతిష్ఠాః యజుష్టో వహ్నితమస్సోషిటానో విశ్వాన్వేషాకం ప్రమభ్యస్మత్ స్వాహా. సత్వన్నో అగ్నే మమ భవోతి నీతిష్టో అస్యాపుషతో వ్యష్టౌ అవజక్మినో వరుణకం రణానో వీహమృడీకం సహవో నయేధి స్వాహా. త్వమగ్నే అయాస్యయాసన్మనధా హితः అయాసన హవ్యమోహిటే యానో దేహిమేష స్వాహా. ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం సమ స్వాహా ఓం భూర్భవ స్వ స్వాహా. అదితేన్వమగ్రస్తాః అనమదేన్వమగ్రస్తాః సరస్వతేన్వమగ్రస్తాః దేవసమితప్రాధామీః. శ్రీనివాసస్వామినः మహిమాహిగోత్సవకర్మాంగమోపాసనాగ్నౌ లాజహోమం హోష్యే. అదితేన మన్యస్వ అనమదేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసమితప్రసుభా ఇమాన్ లాజానామిత్యభిఘార్యా. ఓం ఇమాన్ లాజానాపపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాం తదగ్నిరనుమన్యతాం. ఇయన్నార్యుపభ్రూతేగ్నౌ లాజానాపపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. भूतायुषास्त्वायुषो दोषधीनाकुं रथेनोत्पत्यन्यस्य सुष्मेनोधस्ताममृताकुम् अनु विश्वावुतत्वया वयं धाराबुधन्या इव अतिगाहे महित्विषः इमान् लाजानापपामि समृद्धिरनान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युपभ्रूतेऽग्नो लाजानापपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा। भूतायुषास्त्वायुषो दोषधीनाकुं रसेनोत्पजन्यस्य सुष्मेनोधस्ताममृताकुम् अनु विश्वाभुतत्मया वयं धारापुतन्या इव अतिगाहे महित्विषः। ॐ इमान् लाजानापपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानापपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा। ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्वमग्स्ताः अनमदेन्वमग्स्ताः सरस्वतीन्वमग्स्ताः देवसमितप्राधामीः श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गमोपासनाग्नौ सर्वहोमान्ते सर्वप्रायश्चित्तार्थम् अतो देवादि वैष्णवहोमं होष्येदितेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमितप्रसवा। ॐ मतो देवा अवन्तनो यतो विघ्नर्विचक्रमे पृथिव्याः सप्तधामभिः स्वाहा। इदं विचक्रमे त्रेधा पदं समूढमस्यमागं श्रे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य यज्ञस्य घा स्वाहा। तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिमेव चक्षुणादरग् स्वाहा। तद्विप्रासो विमन्यमो जागृवागं सस्यमिन्धरे विष्णोर्यत्र मम पदग् स्वाहा। ॐ भू स्वाहा ॐ भव स्वाहा ॐ सव स्वाहा ॐ भव स्वाहा। अदितेन्वमग्स्ताः अनमतेन्वमग्स्ताः सरस्वतीन्वमग्स्ताः देवसमितप्राधामीः अस्य देवस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गमोपासनाग्नौ कर्मधात् पुण्यार्थम् उपरिष्टादन्तो होमं होष्ये अदितेन मन्यस्वा पदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमितप्रसुमा। ॐ यदस्य कर्मणोत्यनेन जं यत्वान्योन्यमिहागरम् अग्निशस्विष्टकृत्वान् सर्वगुस्विष्टकं दहुनं करोतु स्वाहा। अग्नये स्विष्टकृते दहुतहुताहुतीनां कामानाकं समर्थयित्रे स्वाहा। अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा। अग्नये स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा। जन्म आत्मनो मिन्दाभूतग्निस्तत्पुनराः आर्जातमेधावचर्यणि स्वाहा। पुनरग्निश्चक्षुर्धातरिन्द्रो बृहस्पतिः पुनर्मे अस्मिनायमं चक्षुणाधत्तमक्षो स्वाहा। यष्टेभ्यः स्वाहा वशेभ्यः स्वाहा भेषन्तरित्यै स्वाहा निष्कृत्यै स्वाहा दौराध्यै स्वाहा दैमीभ्यः स्वाहा तनूभ्यः स्वाहा आर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा। ॐ येधोऽस्येधेमहि स्वाहा समदसि तेजोऽसि तेजोमयधेहि स्वाहा यमस्य धीमहि मृत्योर्मे वाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे वाहि स्वाहा सोमस्य धीमहि चित्तं मे वाहि स्वाहा वायोर्धीमहि प्राणान्मे वाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे वाहि स्वाहा। सप्तदे अग्ने समित सप्तदिक्मा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयोनिरापरस्वा घृतेन स्वाहा। ऋतधान विद्वान् निष्टुभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा। अग्निर्भुक्तं वेदनभुक्तं द्यौर्भुक्तं पृथिवीभुक्तं वोषधि वनस्पतिगन्धर्वाप्सरसश्चैव भुक्तम् अग्निर्जैनं वेदर्जैनं द्यौर्जैनं पृथिवीजीर्णं वोषधि वनस्पतिगन्धर्वाप्सरसश्चैव जीर्णं समन्तां बर्हिर्हविजाकृतेन समादित्येन वसुभिः संवृद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्तां दिव्यं नभो गच्छतु यत् स्वाहा। आद्यशेषं इन्द्राय जुहोमि स्वाहा। अग्निस्तृप्यतो वेदस्तृप्यतो द्योस्तृप्यतो पृथिवीतृप्यतो ब्रह्माद्यास्तृप्यन्तां वोषधि तृप्यन्तां मे दक्षिणपितृप्यता महाप्रपितामहाश्चाक्षय्य मस्तु तृप्यन्ताम् अदितेन्वमग्स्ताः अनुमतेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसमितप्राधामीः आवाहनदेवताभ्यो नमः। यदा सुखं यदा स्थानं प्रवेशयामि पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा। అక్షితమక్షిత్యై జుహోమి అక్షితమసి మామే జ్యేష్ఠాః వరసిష్టాగహ్వరేష్టోక్రం వచో అపాపధీన్ త్వేషం వచో అపాపధీగు స్వాహా ఊర్ధ్వం యజ్ఞం నయతం మాజీహ్వరతమత్రణమేధామశ్మన్ పృథివ్యా దివో మా విష్ణుమతమా పృథివ్యా స్వాహా పశ్చిమతః పరిధిమపనయా దక్షిణతః పరిధిమపనయా ఉత్తరతః పరిధిమపనయా పశ్చిమతో విష్ణోः సుదనమసి దక్షిణతో విష్ణోः సుదనమసి ఉత్తరతో విష్ణోः సుదనమసి ప్రాచ్యాం విష్ణోः సుదనమసి సర్వానన్యాన్ ప్రసమూహ్య గ్రంథీన్ విస్తృత్యార్భిప్రోక్ష్య ఆప్యాయంతామితి జుహోతి ఆప్యాయంతామాపవోషధయో మరుతాం పృషదయస్తదివం గచ్చతతో నో వృష్టిమేరయ స్వాహా శుద్ధ్యంతాం దేవసదనకం శుద్ధ్యంతాం దేవసదనం భూతిస్మాతేర్లభతే నిత్యకం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారతయో భూతిః ఆదిత్య సోమో నమః త్రయాయుషం జమదగ్నే కశ్యపస్య త్రయాయుషం యద్దేవానాం త్రయాయుషం తన్మే అస్తు త్రయాయుషం త్రయాయుషం జమదగ్నే కశ్యపస్య త్రయాయుషం యద్దేవానాం త్రయాయుషం తన్మే అస్తు త్రయాయుషాం. త్రయాయుషం జమదగ్నే కశ్యపస్య త్రయాయుషం యద్దేవానాం త్రయాయుషం తన్మే అస్తు త్రయాయుషాం. దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రయాయుషాం. దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రయాయుషాం. ఆపోహిష్టామయో భవత్తానమూర్జే దధాతనామహేరణాయ చక్షసే యో వశ్యవతమోరసస్తస్య భాస్మా అరంగమామోయస్య క్షయాయ జన్మధా ఆపో జనయథా జనః. యత్తే అగ్నేరేజస్తే నాహంతే జస్మీ భూయాసం యత్తే భూయాసం యత్తే అగ్నే హరస్తే నాహకం హరస్మీ భూయాసం మయ మేధామయ ప్రజామయ యజ్ఞస్తేజో దధాతమయ మేధామయ ప్రజాం మయేంద్ర ఇంద్ర ఇంద్రధాతమయ మేధామయ ప్రజామయ సూర్యో భ్రాజో దధాతో మంత్రహీనం క్రియాహీనం భక్తహీనం హుతాసనాయ కృతమయా దేవ పరిపూర్ణతస్తే ప్రాయశ్చిత్తాని తేజాను హోమకర్మాత్మకాని వేతాని శేజామశేషానాం కృష్ణానుస్మరణం బ్రహ్మకాయేన వాచా మనసేంద్రియేణ వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. సర్వం శ్రీమన్నారాయణాయేతి సమర్పయామి. బ్రహ్మణే నమః సోమాయ నమః పునఃపాద్రఘ్యాయ యథాసుఖం ప్రవేశయామి. అగ్నిపురుషాయ నమః పునఃపాద్రఘ్యాచమనీయం సమర్పయామి. అగ్నిపురుషాయ నమః గుడోపహారం నివేదయామి. ఆజ్యోపహారం నివేదయామి. అగ్నిపురుషాయ నమః సర్వోపచారాన్ సమర్పయామి. యజ్ఞేశ్వరాయ నమః ఆజ్యోపహారం నివేదయామి. సర్వోపచారాన్ సమర్పయామి. భగవత్ సమారోపణం సర్వం శ్రీ శ్రీనివాసార్పణం అస్తు. Bye. తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు మగని కంటే పెండ్లి కూతురు, బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।